नमस्ते नमस्ते। अधुना सम्यक् अस्ति। इदानीं पश्यतु महोदय, आम् चलति आम् आम् एवं आम्। सर्वेपि आगतवन्तः एव। एवं इतोपि केचन सन्ति। एकनिमेषं तत्र अपेक्षां कृत्वा तत्र आरम्भं कुर्मः। अस्तु। मम ध्वनिः स्पष्टम् आयाति वा? आमाम्। अस्तु अस्तु। कुत्र काचित् नेट्वर्क् समस्या अस्ति। मध्ये मध्ये यदा न श्रूयते कोऽपि कृपया सूचयन्तु, तदा अपेक्षां करोमि वा। अस्तु, सर्वेभ्यः नमस्कारः। धमन्व्रत धयमन्त्रस्य उच्चारणं करोतु। धमन्व्रत श्रूयते वा? आं महोदय। आम्, तर्हि धयमन्त्रस्य उच्चारणं करोतु कृपया। ध्ये मन्त्र पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम् संस्कृतस्य प्रचाराय नैजं सर्वं ददाम्यहं संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम् संस्कृतस्य कृते जीवन संस्कृतस्य कृते यजन आत्मनम् आहुतं मन्ये वन्दे संस्कृतमातरम्। धन्यवादः भ्राता। सर्वेभ्यः नमस्कारः, स्वागतं च। अद्य अस्माकं षष्ठीकक्षा अस्ति। अद्यतनकक्षायाः शिक्षकः अस्ति श्रीमान् अर्जुननाथ महोदयः। महोदयस्य गृहं श्रीभूमिजनपदस्य आनिपुर इति ग्रामे। प्रायशः वयं सर्वे जानीमः, महोदयस्य प्रयत्नेन अधुना महोदयस्य ग्रामः संस्कृतग्रामः अस्ति। महोदयः संस्कृतभारत्याः पूर्वप्रान्तमन्त्री, प्रशिक्षणप्रमुखः, पत्राचारशिक्षकः च आसीत्। इदानीं प्रान्तसदस्यत्वेन महोदयः कार्यं कुर्वन् अस्ति। व्यक्तिगतजीवने महोदयः मुक्तियुद्ध पीताम्बरकुर्मी आदर्शविद्यालयस्य गणितशिक्षकः अस्ति। अद्य अस्माकं परं सौभाग्यम् अस्ति यत् वयं महोदयस्य सान्निध्ये अध्ययनस्य अवसरं प्राप्तवन्तः। इदानीं महोदयाय निवेदयामि, कृपया कक्षायाः शुभारम्भं करोतु इति। धन्यवादः। सर्वेभ्यः नमस्कारः। ध्वनिः तु स्पष्टमस्ति इति मन्ये। यदि आमाम्। कदाचित् समस्यां करोति चेत् कृपया सूचयन्तु। अ, विषयः तु निर्दिष्टः एव अस्ति। अद्यतः पूर्वमपि केचन विषयाः कक्षायां चर्चिताः सन्ति। तो अद्य मम उपरि यत् दायित्वमस्ति, तृतीयपाठस्य किञ्चित् चर्चाकरणार्थं शिक्षापाठ्यक्रमस्य। तो वयं सर्वे जानीमः एव, प्रत्येकस्मिन् पाठे अत्र भिन्नभिन्नविषयाः क्रमशः दत्तमस्ति। यथा आरम्भे व्याकरण अंशः अपि अस्ति, पुनः प्रहेलिका अस्ति, सुभाषितमस्ति। भिन्नभिन्नविषयाः प्रत्येकस्मिन् पाठे एव क्रमशरूपेण तत्र संयोजिताः सन्ति। तो सर्वं विषयं पाठनीयमेव अस्ति तथापि नास्ति। केचन विषयाः बहु सरलविषयाः सन्ति, यत् वयं सर्वे अपि स्वयं पुस्तकतः पठितुं शक्नुमः। केचन विषयाः सन्ति किञ्चित् बोधनीयाः, किञ्चित्
वयं बोधयामः चेत् चर्चां कुर्मः चेत् सरलं भवति। अतः प्रयत्नं करोमि, यद्यत् कठिनं किञ्चित् कठिनं विषयमस्ति किञ्चित् सरलं कृत्वा अभ्यासं कारयामि। आशां करोमि सर्वे अपि सहयोगितां कुर्वन्तु, अ, सर्वे अपि अभ्यासे भागग्रहणं कुर्वन्तु इति निवेदयामि सर्वान्। अ, अतः अत्र बहुजनाः मम मत्तः ज्येष्ठाः अपि सन्ति। पाठने अपि कदाचित् अशुद्धमपि भवितुमर्हति, ये सर्वेषां ज्ञानं समानं न भवति। मूलतः अहं गणितशिक्षकः एव अस्मि। संस्कृतविषये तत्र संस्कृतभारतीतः प्रशिक्षणं प्राप्य एव किञ्चित् मात्रं जानामि। तो स्वगुणेन सर्वे अपि आ, चर्चां कुर्वन्तु, कृत्वा यावत् शक्यम् अहमपि सहायतां करोमि। अस्तु, तृतीयपाठस्य आरम्भे एका सूक्तिः अस्ति, उत्तमा सूक्तिः अस्ति, भवितव्यानां द्वाराणि भवन्ति सर्वत्र इति। भवितव्य, होने वाला इति, जा घटबे, भवितव्य, यद् भविष्यति एव अस्माकं जीवने, अस्माकं संसारे यद् यत् घटितव्यमस्ति, भवितव्यमस्ति, यद् यद् विषयं, तेषां द्वारं, तेषां मार्गः सर्वदा उद्घाटितः भवति। यद् भविष्यति एव तस्य विरोधं कृत्वा कोऽपि लाभः न भवति। यद् भविष्यति एव, भवितव्यमेव, तस्य विषये बहु चिन्तनं कृत्वा लाभः नास्ति। भविष्यति एव, पुनः तत् निराकरणं कोऽपि कर्तुं न शक्नोति। सर्वत्र मार्गः उद्घाटितः भवति, मार्गः परिष्कारः भवति। यद् भवितव्यं तद् भविष्यति एव इति तस्य अर्थः। अस्तु, प्रथमं व्याकरण अंशः अस्ति एतस्मिन् पाठे। कृदन्ताः इति विषयः चलति। कृदन्तः इत्युक्ते कृत् प्रत्ययान्तः शब्दाः, वा कृत् प्रत्ययन्तानि पदानि वयम् अभ्यासं कुर्मः। प्रत्ययः प्रायः पञ्चविध प्रत्ययाः सन्ति संस्कृतव्याकरणे, वयं जानीमः। तन्मध्ये एकमस्ति कृत् प्रत्ययः। तो प्रत्ययस्य एकः प्रकारः अस्ति कृत् प्रत्ययः। तो धातुना सह तस्य व्यवहारः भवति। धातुना सह, धातु इत्युक्ते क्रियाणां मूलं, क्रियायाः मूलं धातु। तो धातुना सह यः प्रत्ययः युक्तः भवति सामान्यतः, सः एव कृत् प्रत्ययः इति उच्यते। तो कृत् प्रत्ययः इति प्रत्ययानाम् एकः प्रकारः अस्ति केवलं। तो कृत् तत् मध्ये बहु प्रत्ययाः सन्ति। कृत् प्रत्ययाः, तन्मध्ये एकः अस्ति क्षत्रिप्रत्ययः, यस्य अभ्यासम् अधुना चलति। गतकक्षायामपि ह्यः अपि वयं क्षत्रिप्रत्ययस्य विषये प्रायः वयं चर्चां कृतवन्तः स्युः। तो तत्र गतदिने पाठ्यक्रमे प्रायशः क्षत्रिप्रत्ययस्य प्रथमा विभक्तौ वयम् अभ्यासं कृतवन्तः। अद्य तस्य द्वितीया विभक्तिप्रयोगं वयं कुर्मः। आरम्भे पुंलिङ्गे अभ्यासं चलति। गतदिने अपि वयं क्षत्रिप्रत्ययस्य पुंलिङ्गे प्रयोगं कृतवन्तः। प्रथमा विभक्तौ एकवचनं बहुवचनं च। अद्य तस्यैव किञ्चित् पुनः स्मरणं कृत्वा वयम् अग्रे गच्छामः। क्षत्रिप्रत्ययस्य द्वितीया विभक्तौ कथं प्रयोगः भवति तद्विषये वयम् अभ्यासं कुर्मः।
तो गतदिने वयं पठितवन्तः एव शत्रुप्रत्ययस्य व्यवहारः कुत्र भवति इति। सर्वेपि जानन्ति, यदा किमपि कार्यं चलमानं भवति, यथा आङ्ग्लभाषया वयं कण्टिन्युवस् इति वदामः। तो कण्टिन्युवस् टेन्स् यदा भवति तदा एव धातुना सह शत्रुप्रत्ययस्य प्रयोगं वयं कुर्मः। यथा एकं लघुवाक्यमत्र लिखितमस्ति, बालकः गच्छति। स्क्रीन् इत्यादि दृश्यते वा? वाक्यानि दृश्यते? कापि समस्या नास्ति तु? दृश्यते। श्रवणम् अस्तु, श्रवणं दर्शनं सर्वं स्पष्टमस्ति? आं स्पष्टमस्ति। अस्तु अस्तु। अवगमने अपि यदि काठिन्यं भवति, कुत्रचित् समस्या भवति, कृपया सर्वे कोऽपि मैक्रोफोन् तद् उद्घाट्य प्रश्नं कर्तुं शक्नोति। मातृभाषया अपि प्रश्नं कर्तुं शक्नोति, असुविधा नास्ति। अस्तु। बाबु, कठिनं शब्दं भवति चेत् आवश्यकं चेत् अनुवादमपि करोमि। भवन्तः निश्चयेन कठिनं भवति चेत् प्रश्नं कुर्वन्तु। तो बालकः गच्छति इति सामान्यवाक्यमस्ति। तद् वर्तमानकाले लिखितमस्ति वाक्यं, बालकः गच्छति। अस्मिन् वाक्ये बालकः कर्ता, गच्छति इति क्रियापदं। तो तत्र गच्छति क्रियापदं कथं भवति? तस्याः क्रियायाः मूलमस्ति गम् धातु। क्रियायाः यत् मूलं भवति तद् धातु इति कथ्यते। तो गम् धातु तत्र लट् लकारस्य ति इति युक्तं भवति। लट् लकारः इत्युक्ते यत् वर्तमानकाले यस्य व्यवहारः भवति। तो गच्छति, गम् धातु लट् ति, गच्छति वर्तमानकाले, सिम्पल् प्रेजेण्ट् इति। इदानीं यदा वयं कण्टिन्युवस् कुर्मः, प्रेजेण्ट् कण्टिन्युवस् इत्युक्ते बालकस्य गमनं चलति इति अर्थं यदा बोधयामः, तदा गच्छति स्थाने वयं वदामः बालकः गच्छन् अस्ति। गच्छन् अस्ति, गच्छति इत्युक्ते सिंपल प्रेजेंट, जाए, जाता है हिंदी में। तो गच्छन् अस्ति इत्युक्ते बालकस्य गमनं चलति। इदानीं वर्तमानकाले तस्य गमनं चलति। द बॉय इज गोइंग इति अर्थः। तो अत्र किमस्ति? गच्छति क्रियापदे गम धातु लट् ति, लट् लकारस्य ति इति युक्तं भवति। किन्तु अत्र गच्छन् अस्ति यदा वदामः तो गम धातुना सह शत्रुप्रत्ययः युक्तं भवति। शत्रुप्रत्ययस्य पुंलिङ्गरूपं बालकः पुंलिङ्गशब्दः, अतः शत्रुप्रत्ययस्य पुंलिङ्गरूपम् अस्ति प्रथमा विभक्तौ एकवचने गच्छन् इति। अस्तु, तादृशमेव यदा वयं पठति इति क्रियापदं स्वीकुर्मः, पठति, तत्र पठ् धातु शत्रुप्रत्यय पुंलिङ्ग प्रथमा एकवचने किं भविष्यति? पठन्। गच्छति गच्छन्, पठति पठन्। अस्तु, स्पष्टमस्ति वा विषयं? तद् गतदिने प्रायशः वयं पठितवन्तः। एतावत् पर्यन्तं सर्वेषां स्पष्टमस्ति किम्? एकवारं किमपि हस्तचिह्नं दर्शयन्ति चेत् अवगन्तुं शक्नोमि अहम्। कापि समस्या अस्ति तावत् पर्यन्तम्? अस्तु, बालकः गच्छन् अस्ति। तो गम धातु गच्छन् इति रूपं कथं भवति? गम धातु
कर्तृ प्रत्ययः तस्य पुंलिङ्गरूपमस्ति। प्रथमा विभक्ति किमर्थं बालकः इति कर्ता वयं जानीमः कर्तरि प्रथमा, तो बालकस्य प्रथमा अथवा बालकस्य एव विशेषणमस्ति। बालकः किं कुर्वन्नस्ति, गच्छन्नस्ति, तो तदर्थं तत्रापि प्रथमा विभक्ति एकवचने रूपमस्ति। यदि वदामः बालकः पठति, इदानीं यदा पठनं चलति अधुना किं वदामः, बालकः पठन् अस्ति। लेखनं चलति तस्य लिखन् अस्ति। गच्छति गच्छन् अस्ति। पठति पठन् अस्ति। लिखति लिखन् अस्ति इति रूपं भवति क्षत्रिप्रत्ययस्य। तो तद् बहु सरलं। वयम् एकवचनं बहुवचनं जानीमः, गच्छति गच्छन्ति, तत्र ति माइनस् करोतु, क्षत्रिप्रत्ययस्य रूपम् आगच्छति। गच्छन्, पठन्, लिखन्, खादन्, पश्यन्, एवं क्षत्रिप्रत्ययस्य पुंलिङ्गस्य रूपम्। इदानीं यदि वयं बालकः इति अस्मिन् वाक्ये कर्तृपदमस्ति, इदानीम् एतत् पदं यदि कर्मपदं भवति, यथा चिन्तयतु अहं बालकम् आह्वयामि। बालकः गच्छन् अस्ति मार्गे, बालक जा रहा है, उसको आह्वान करना है। बालकः गच्छन् अस्ति, बालकम् आह्वयामि, जाता हुआ व चलता हुआ बालक को बुलाना है। तो गच्छन्तं बालकम् आह्वयामि। बालकः प्रथमा विभक्ति, बालकम् इति द्वितीया विभक्ति। कीदृशं बालकं, बालकः किं कुर्वन् अस्ति, गच्छन् अस्ति। बालकः कीदृशः, गच्छन् बालकः, चलता हुआ, जाता हुआ चलता हुआ, जा रहा बालक, चलते थाका बा जेते थाका छेले। तो तम आह्वयामि, गच्छन्तं बालकम् आह्वयामि। बालकः बालकं प्रथमा द्वितीया, तो तादृशं गच्छन् गच्छन्तं, गच्छन् बालकः गच्छन्तं बालकम्, अहं गच्छन्तं बालकम् आह्वयामि। अत्र बालकम् इति कर्मपदम्, अत्र कर्तृपदं वा कर्ता अहम् इति, अहं कर्ता, अहं बालकम् आह्वयामि, कर्ता कर्म क्रिया। इदानीं कर्मपदस्य विशेषणरूपेण एतत् क्षत्रिप्रत्ययान्तं रूपं व्यवहारं भवति अत्र। तो अहं गच्छन्तं बालकम् आह्वयामि। गम धातु, क्षत्रिप्रत्यय पुंलिंग, द्वितीया विभक्ति। अस्तु, सर्वे ज्ञातवन्तः वा? तत्र किमपि न श्रूयते, भवतां पक्षतः किमपि न वदन्ति चेत् अहं ज्ञातुं न शक्नोमि, मम कथनं श्रूयते वा ज्ञायते वा इति किमपि ज्ञातुं न शक्यते इतः। तो कृपया मध्ये मध्ये वदन्तु, आं वा न, अथवा हस्तस्य सिम्बल् भवति, हस्तचिह्नं भवति, तत्र नोदन्ति चेत् चिह्नं दृष्ट्वा ज्ञातुं शक्नोमि स्पष्टमस्ति इति। स्पष्टमस्ति चेदेव अग्रे पाठयितुं शक्यते। यदि अवगमनं न भवति तर्हि कथं पाठयामि इति। तदर्थं कृपया किमपि सूचयन्तु भवन्तः। एतावत् पर्यन्तं किं स्पष्टमस्ति वा?
हरि ओम्। श्रूयते महोदय? हाँ, किम् अपि न ज्ञायते मया। अवगच्छन्ति वा न? आं महोदय। एवं। हाँ, वक्तव्यं तर्हि। अस्तु। तो शत्रुप्रत्ययः कुत्र व्यवहारः भवति? कण्टिन्यूस् टेन्स् मध्ये व्यवहारं भवति इति वयं जानीमः। तत्र संस्कृतवाक्ये तत् विशेषणरूपेण तत्र भवति। बालकः अस्ति, बालकः अत्र कीदृशः, किं कुर्वन् अस्ति वा कीदृशः अस्ति? गच्छन् अस्ति, गच्छन् बालकः। बालकस्य विशेषणमेव अस्ति। हा, तो इदानीं कीदृशं बालकम् अहम् आह्वयामि? गच्छन्तं बालकम् आह्वयामि। बालकं द्वितीया, गच्छन्तम् इति अपि द्वितीया। शत्रु प्रत्ययस्य द्वितीया विभक्तौ प्रयोगः। एवं तादृशं कतिचन रूपाणि वयम् अभ्यासं कुर्मः। भवतां पुस्तके तदेव अस्ति लिखितं, किञ्चित् व्याकरणम् अंशं बोधनार्थम् अहं तादृशं किञ्चित् निर्माणं कृतवान्, तावदेव। समानविषय एव अस्ति। गम् धातुः वर्तमानकाले रूपं कथं भवति? गच्छति। शत्रुप्रत्यय पुंलिंग प्रथमा एकवचने गच्छन्, द्वितीया एकवचने गच्छन्तम्। गम धातु क्रियापदमस्ति गच्छति, गच्छन् प्रथमा विभक्ति, गच्छन् द्वितीया विभक्ति, गच्छन्तम्। गतदिने वयं प्रथमा विभक्ति प्रयोगं कृतवन्तः। अद्य द्वितीया विभक्ति विषये अधिकं ध्यानं दद्मः। अग्रे अस्ति पठ् धातु। लट् लकारे पठति। शत्रु प्रत्यय पुंलिंग प्रथमा एकवचने पठन्, द्वितीया एकवचने पठन्तम्। पठति, पठन्, पठन्तम्। अस्तु। अग्रे पश्यन्तु। अप उपसर्ग ह्री धातु। अपहरण इति क्रिया, चौर्यकार्यमिति, चोरयति इति अर्थः। अपहरति। अप इति उपसर्गः, धातु अस्ति ह्री धातु। अपहरति वर्तमानकाले रूपमस्ति अपहरति। शत्रुप्रत्ययान्तं रूपं कथं भवति? अपहरन्, गच्छन्, पठन्, अपहरन् प्रथमा विभक्तौ। द्वितीया विभक्तौ अपहरन्तम्, गच्छन्तम्, पठन्तम्, अपहरन्तम्। अस्तु। प्रथमा द्वितीया गच्छन् गच्छन्तम्, पठन् पठन्तम्, अपहरन् अपहरन्तम्। रूपाणि एकवारं पश्यामः, अनन्तरं वाक्यस्तरे अपि वयं प्रयोगं कुर्मः। पत् धातु, पतनमिति। पतति शत्री प्रथमा, पतन् द्वितीया, पतन्तम्। पुंलिङ्गे एव सर्वाणि रूपाणि। अभ्यासं कुर्मः आरम्भे। वि उपसर्ग आप धातु। व्याप्नोति। आप धातु रूपं भवति आपनोति। वि उपसर्ग आप धातु व्याप्नोति। व्याप्य व्याप्त करना इति। व्याप्नोति। शत्री प्रथमा विभक्तौ व्याप्नुवन्, गच्छन् पठन् अपहरन् पतन् व्याप्नुवन्। द्वितीया विभक्ति व्याप्नुवन्तम्। धाव धातु दौड़ना। धावति, धावन्, धावन्तम्। नृत्य धातु नृत्यति, नृत्यन्,
नृत्यन्तम् अत्र किञ्चित् मम लेखने अशुद्धता अस्ति किञ्चित् सम्यक् कृत्वा एव पठन्तु भवन्तः नृत्यन् द्वितीयविभक्ति कथं भविष्यति नृत्यन्तम् इति यथा गच्छन्तं पठन्तं अपहरन्तं पतन्तं व्याप्नुवन्तं धावन्तं नृत्यन्तम् इति किञ्चित् शुद्धं करणीयम् चूर् धातु चोरयति अपहरति समान अर्थः चोरयति चोरयन् चोरयन्तम् इति रूपाणि वयं दृष्टवन्तः शत्रुप्रत्ययस्य प्रथमा विभक्तौ कथं रूपाणि भवन्ति द्वितीया विभक्तौ च कथं रूपाणि भवन्ति इति वयं दृष्टवन्तः इदानीं किञ्चित् वाक्यस्तरे अपि वयम् अभ्यासं कुर्मः हाँ तो वाक्यस्तरे कथमिति वयं पूर्वतनं वाक्यं दृष्टवन्तः गम धातु यथा बालकः गच्छन् अस्ति इदानीम् एकं समानं वाक्यं चिन्तयतु बालकः गच्छन् अस्ति अहं गच्छन्तं बालकम् आह्वयामि वा अहं गच्छन्तं बालकं पश्यामि गच्छन्तं बालकं पश्यामि गच्छन्तं बालकम् आह्वयामि तादृशं वाक्यं वयं निर्माणं कुर्मः यथा चिन्तयतु इदानीम् एकः बालकः पठति पठति पठन् अस्ति तस्य पठनं चलति इति चिन्तयतु पठन् अस्ति बालकः पठन् अस्ति इति अस्तु इदानीं बालकः पठन् अस्ति तस्य द्वितीया विभक्तौ प्रयोगं कुर्वन्तु कथं भवति भवन्तः वदन्तु बालकः पठन् अस्ति इदानीं यथा बालकः गच्छन् अस्ति अहं गच्छन्तं बालकम् आह्वयामि इदानीं बालकः पठन् अस्ति इदानीं पठन्तं बालकं किमपि करोतु कः वदति अहं पठन्तं बालकं पश्यामि। बहु उत्तमम् अहं पठन्तं बालकं पश्यामि तादृशम् इतोपि एकं वाक्यं कोऽपि वदति वा पठन्तं बालकं किं करोति कृपया स्वयमेव वक्तुं चेष्टां कुर्वन्तु तदा एव मुखे आगच्छति वाक्यानि अहं पठन्तं बालकं सहायतां करोमि। उत्तमम् अहं पठन्तं बालकं सहायतां करोमि बहु उत्तमम् अन्य कोऽपि वक्तुम् इच्छति वा अर्जुन महोदय अर्जुन उपाध्याय महोदय वदति वा शुद्धम् अशुद्धं चिन्ता नास्ति वयं प्रयत्नं कुर्मः चेत् उत्तमम् प्रीतं महोदय प्रीतं देव महोदय ततः श्रूयते किम् अहं न अवगच्छामि किमपि भवन्तः शृण्वन्ति वा अवगच्छन्ति वा किमपि महोदय हा श्रूयते श्रूयते किन्तु महोदय। ते किमपि न वदन्ति इति कारणेन ते शृण्वन्ति वा ततः श्रूयते वा इति कथं जानामि अन्ये कोऽपि किमपि न वदन्ति सुमन महोदय श्रूयते किम् आं महोदय। तर्हि किञ्चित् प्रयत्नं करोतु महोदय एकं वाक्यं वदति वा बालकः पठन् अस्ति चिन्तयतु तस्य पठनं चलति बालकः पठन् अस्ति इदानीं भवान् बालकं किं करोति एकं वाक्यं वदतु भवान् बालकं किं करोति बालकम् आह्वयति वा बालकं पश्यति वा किं करोति कृपया वदतु हरि ओम् एवं पाठने आनन्दः न आगच्छति भो
भवन्तः न वदन्ति किमपि। बालकः धावन् अस्ति। हा, बालकः पठन् अस्ति। वदतु अहं बालकं पश्यामि। हा? अहं बालकं पश्यामि। इदानीं कीदृशं बालकं पश्यामि? बालकः तु पठन् अस्ति। अहं पठन्तं बालकं पश्यामि। स्पष्टं वा? अहं पठन्तं बालकम् आह्वयामि। अहं पठन्तं बालकं सहायतां करोमि। अस्तु, द्वितीया विभक्ति एवं शत्रुप्रत्यये द्वितीया विभक्ति प्रयोगः। अग्रे पश्यन्तु, पतति। चिन्तयतु, शिशुः पतति। हा, शिशुः पतति, पत् अस्ति, पतिष्यति। पालङ्कतः पतन् अस्ति, शिशुः पतन् अस्ति, तस्य पतनं चलति। पतन् शिशुं किं कर्तुं शक्नुमः? अहं पतन्तं शिशुं धरामि, वा गृह्णामि, ग्रहणं करोमि। अहं पतन्तं शिशुं गृह्णामि। भविष्यति वा? चिन्तय, उपरितः किमपि बालकः पतति, अहं पतन्तं बालकं गृह्णामि। स्पष्टम्? एवं कथं पाठयामि भो? भवतां पक्षतः किमपि शालाशब्द किमपि नास्ति। एवं तु वान् वे अहं पाठयितुं न शक्नोमि। संशयः अस्ति चेत् वक्तव्यः, चेत् प्रयत्नः तु करणीयः। शुद्धं भवतु वा अशुद्धं भवतु, चिन्ता नास्ति, प्रयत्नः तु करणीयः। विषयस्य स्पष्टता नास्ति वा, अहं बोधयितुं न शक्नोमि वा इति न ज्ञायते किमपि। स्पष्टमस्ति महोदय। तर्हि किं करोमि वदतु? कति जनाः वदन्ति केवलं सञ्चयिता मानसी सुमन्दा किञ्चित् उक्तवान्। स्पष्टमस्ति चेत् वक्तव्यम्। अग्रे सरलमिति चिन्तयतु। यदि कठिनं लगति मम पाठनं वक्तव्यं, तदा एव इतोपि सरलं कर्तुं प्रयत्नं करोमि अहं। किमपि न वदन्ति चेत् न ज्ञायते न। इदानीं चिन्तयतु, मेघः आकाशे, मेघः तद् व्याप्नोति, मेघः व्याप्नुवन् अस्ति। मेघस्य विस्तारः भवति, व्याप्तिः व्याप्तिः भवति आकाशे। व्याप्तिः, मेघः व्याप्नुवन् अस्ति। इदानीम् अहं व्याप्नुवन्तं
मेघं पश्यामि। सरलं चिन्तयतु, पश्यामि इति एव चिन्तयतु आरम्भे। हा? एकं सरलं बालकः बालकः व्याप्नुवन्तं मेघं दृष्ट्वा आनन्दम् अनुभवति। बहु उत्तमं, बहु उत्तमं। बालकः व्याप्नुवन्तं मेघं दृष्ट्वा आनन्दम् अनुभवति। अस्तु, उत्तमं। यदि कठिनं लगति, सरलं चिन्तयितुं शक्यते। केवलं पश्यामि इति क्रियापदं स्वीकुर्वन्तु। हा? तो किं भवति? अहं गच्छन्तं बालकं पश्यामि, अहं पठन्तं छात्रं पश्यामि। हा? अतः चिन्तयतु अपहरति, अपहरति, अपहरन्। चिन्तयतु चौरः, चौरः धनम् अपहरति, चौरः धनम् अपहरति। अपहरन् अस्ति इति दृश्यते इदानीं। चिन्तयतु, इदानीं सः चौरः धनम् अपहरन् अस्ति, चौरः धनम् अपहरन् अस्ति। इदानीम् आरक्षकः पश्यति, वा आरक्षकः चौरं गृह्णाति, धरति वा गृह्णाति। तो आरक्षः कीदृशं चौरं गृह्णाति? अपहरन्तं, धनम् अपहरन्तं चौरं गृह्णाति। आरक्षकः धनम् अपहरन्तं चौरं गृह्णाति। एवं शिशुः व्याप्नुवन्तं मेघं पश्यति। वा अहं पतन्तं शिशुं गृह्णामि। धावति, धावति, कोऽपि धावति। बालकः धावति वा, अश्वः धावति वा? अश्वः धावति चिन्तयतु। इदानीं वाक्यं कः वदति? अश्वः धावन् अस्ति। प्रथमविभक्तौ अश्वः धावन् अस्ति। इदानीं द्वितीयविभक्तौ प्रयोगं कुर्वन्तु, कथं भविष्यति? अश्वः धावन् अस्ति। इदानीं धावन्तम् अश्वं, धावन्तम् अश्वं किं करोति? वदतु मानसी वा सञ्चयिता। ये वदन्ति ते एव वदन्तु, अन्ये न वदन्ति किं करोमि? बालकः धावन्तम् अश्वं पश्यति। बस्, सरलं वदतु, चिन्ता नास्ति। इदानीं चिन्तयतु, नर्तकः नृत्यं करोति, नृत्यति वा नृत्यं करोति। तो नृत्यन् अस्ति नर्तकः। शत्रिप्रयोगं कृत्वा कथं वदामः? नृत्यन् अस्ति, तस्य नृत्यं चलति अधुना। नृत्यन् अस्ति। इदानीं नृत्यन्तं नर्तकं वदतु वाक्यं। कः वदति? महोदय पुनः एकं नर्तकः नृत्यन् अस्ति, नर्तकस्य नृत्यं चलति इति अर्थः। नर्तकः नृत्यन् अस्ति। इदानीं किं वदामः? नृत्यन्तं नर्तकम्। महोदय तर्हि अत्र लेखने अशुद्धमस्ति, अहं पूर्वमेव उक्तवान्। अत्र द्वितीयविभक्ति लेखने किञ्चित् अशुद्धमस्ति। नृत्यन्तं भविष्यति। द्वितीयविभक्तौ नृत्यन्तं, प्रथमविभक्तौ नृत्यन्, द्वितीयविभक्तौ नृत्यन्तं। वदतु। शिक्षिका नृत्यन्तं बालकं पश्यति, बस्, माता नृत्यन्तं शिशुं पश्यति। उत्तमं। नृत्यन्तं शिशुं पश्यति, उत्तमं। चोरयन्, अपहरन् समानार्थः। चौरः चोरयन् अस्ति, चोरयन्तं प्रयोगं करोतु द्वितीयविभक्तौ। चोरयन्तं, चोरं, किमपि वदतु। सञ्चयिता भगिनी वदति वा? अहं चोरयन्तं बालकं ताडयामि। उत्तमम्, उत्तमं। चित्रग्राहकः चोरयन्तं न भवति। किं किं भविष्यति? किं वक्तुम् इच्छति वदतु। चिन्ता नास्ति। मानसी भगिनी, तस्य चित्रं यदि कोऽपि नेतुम् इच्छति तर्हि? कस्य चित्रं? चौरन्तं चौरम्। ओहो, एवं वा? न भविष्यति, तत्र तु षष्ठीविभक्ति भविष्यति न किम्? चोरं किं चित्रग्रहणं करोति वा?
भविष्यति वा वाक्यम्? एवं षष्ठी विभक्ति द्वारा सम्यक् भविष्यति तत्र। अत्र तु न भविष्यति। षष्ठी विभक्ति प्रयोगं कुर्मः चेत् सम्यक् भविष्यति, तत्र द्वितीया न इति। चोर चोरयतः चोरस्य चित्रं गृह्णाति इति। अस्तु, तो स्पष्टमस्ति न? प्रथम एकवचनरूपं तु स्पष्टमस्ति, वाक्यस्तरे अपि वयम् अभ्यासं कृतवन्तः। अधुना तत्र अस्माकं पुस्तके अपि तादृशं वाक्यं लिखितमस्ति, वयम् अर्थम् इदानीम् अवगन्तुं शक्नुमः आनन्देन। तत्र पुस्तके यानि वाक्यानि लिखितम् अस्ति, कानि वाक्यानि तत्र सन्ति? प्रथमवाक्यं किमस्ति? तत्र अर्थस्य अवगमने कष्टमस्ति वा? इदानीं तु वयं ज्ञातवन्तः शत्रुप्रत्ययस्य रूपं किमिति। प्रायशः आनन्देन ज्ञास्यामः। पिता पठन्तं बालं दृष्ट्वा हृष्टवान्, इत्युक्ते आनन्दितः अभवत् इति अर्थः। हृष्टवान्, हर्षं प्राप्तवान् इति, आनन्दं प्राप्तवान्, हृष्टवान्। पिता पठन्तं बालं दृष्ट्वा हृष्टवान्। अत्र क्षत्री प्रत्ययान्तं पदं किमस्ति? पठन्तं। स्पष्टं वा? पठ धातु क्षत्री, द्वितीया विभक्ति एकवचनं न? पठन्तम्। अग्रिमवाक्ये किमस्ति? जनाः वनं गच्छन्तं रामम् अवलोक्य रुदितवन्तः। रामः किं कुर्वन् आसीत्? वनं गच्छन् आसीत्। रामः वनं गच्छन् आसीत्, तस्य गमनं चलति, गच्छति सः। जनाः पश्यन्ति, जनाः वनं गच्छन्तं रामं पश्यन्ति स्म। जनाः वनं गच्छन्तं रामं दृष्ट्वा रोदनं कृतवन्तः इति अर्थः। स्पष्टं वा? आरक्षकाः अपहरन्तं चोरं बद्धवन्तः। चोरः अपहरन् आसीत्। चोरः किं कुर्वन् आसीत्? अपहरन् आसीत्। आरक्षकाः तं चोरं बद्धवन्तः। कीदृशं चोरम्? अपहरन्तं चोरम्। सः पतन्तं बालं दृष्ट्वा हसितवान्। व्याप्नुवन्तं मेघं दृष्ट्वा मयूराः नर्तितवन्तः। धावन्तं मृगं रामः अनुसृतवान्। रामः हरिणं स्वर्णमृगम् अनुसरणं कृतवान् आसीत्। स्वर्णमृगम् अनुसृतवान्। कीदृशं स्वर्णमृगम् आसीत्? स धावन् आसीत् मृगः। धावन्तं मृगं रामः अनुसृतवान्। मयूरः नृत्यन् आसीत्। मयूरः नृत्यन्तं मयूरम् अवलोक्य सर्पाः पलायितवन्तः। सर्पाः पलायनं कृतवन्तः। कं दृष्ट्वा? मयूरं दृष्ट्वा। मयूरः कीदृश आसीत्? मयूरः नृत्यन् आसीत्। तो मयूरं द्वितीया विभक्ति, नृत्यन्तं मयूरं दृष्ट्वा। कृष्णः नवनीतं चोरयति स्म। तो नवनीतं चोरयन् आसीत् कृष्णः। नवनीतं चोरयन् आसीत्। तो चोरयन्तं कृष्णं गोपी भर्त्सितवती, इत्युक्ते गालीगलाज् कृतवती इति अर्थः। धृतवती, भर्त्सितवती, तिरस्कारं कृतवती इत्यादि अर्थः। चोरयन्तं कृष्णम्, अर्चयन्तं भक्तं, उत्तरम् अजानन्तं छात्रं, गायन्तं गायकम् इति क्षत्री प्रत्ययस्य द्वितीया विभक्तेः एकवचनरूपाणि। अस्तु, अग्रे अग्रे वयं बहुवचनरूपाणि किञ्चित् पश्यामः। एकवचनरूपाणि तु स्पष्टमस्ति।
बालकः क्रीडति, अत्र सामान्यं लट्लकारे अस्ति। क्रीडन् अस्ति इति शत्रुप्रयोगः। हा? क्रीडन् प्रथमविभक्तौ अस्ति अत्र। क्रीडा चलति इति अर्थः। क्रीडन्तं बालकं पश्यतु, भवान् क्रीडन्तं बालकं पश्यतु, द्वितीया विभक्ति। कर्मणि द्वितीया भवति। भवान् क्रीडन्तं बालकं पश्यतु। तत्सर्वम् एकवचनरूपाणि, एतानि वयं ज्ञातवन्तः। इदानीम् एतेषां बहुवचनरूपाणि कथं भवन्ति इति पश्यामः। बालकः क्रीडति, तस्य बहुवचनं किमस्ति? कोऽपि वदतु। बालकः, बालकाः क्रीडन्ति। बालकाः क्रीडन्ति। सामान्यं लट् लकार प्रयोगः अस्ति। क्रीड् धातु लट् अन्ति बहुवचने भवति। लट् ति इति एकवचनरूपं, बहुवचनरूपं लट् अन्ति, क्रीडन्ति। इदानीं तस्य शत्रुप्रयोगः कथं भवति? क्रीडन्तः सन्ति, बालकाः बहुवचने, बालकाः क्रीडन्तः सन्ति। एकवचनरूपं पश्यतु, बालकः क्रीडति, बहुवचने बालकाः क्रीडन्ति। शत्रुप्रयोगं करोतु, बालकः क्रीडन् अस्ति, एकः बालकः, एकवचने एकः बालकः क्रीडन् अस्ति। शत्री प्रथमा एकवचनं, क्रीडन् अस्ति। तस्य बहुवचनं क्रीडन्, बहुवचने क्रीडन्तः। क्रीडन् शत्री एकवचनं, क्रीडन्तः बहुवचनं। क्रीडन् अस्ति, क्रीडन्तः सन्ति, अस्ति एकवचने रूप, अस्ति इत्यस्य बहुवचनं सन्ति। बालकाः क्रीडन्तः सन्ति, बालकः क्रीडन् अस्ति, बालकाः क्रीडन्तः सन्ति। इदानीं द्वितीया विभक्ति कथम् आगच्छति? प्रथमम् एकवचनं पश्यतु, एकवचनं बालकः क्रीडन् अस्ति। तस्य द्वितीया प्रयोगः कथं कृतवान्? भवान् क्रीडन्तं बालकं पश्यतु। तत्र एकः बालकः अस्ति, एकः बालकः क्रीडन् अस्ति, भवान् क्रीडन्तं बालकं पश्यतु। इदानीं तत्र बहु बालकाः क्रीडन्तः सन्ति, क्रीडन्तः सन्ति। इदानीं बालकान् पश्यतु, भवान् बालकान् पश्यन्तु। कीदृशान् बालकान् पश्यतु? क्रीडतः बालकान् पश्यतु, भवान् क्रीडतः बालकान् पश्यतु। तदस्ति द्वितीया विभक्ति प्रयोगः। शत्रुप्रत्ययस्य द्वितीया विभक्ति, पुंलिङ्गे द्वितीया विभक्ति प्रयोगः। क्रीडन्तः बहुवचनं, तदर्थं बहुवचने किं भवति? क्रीडतः द्वितीया बहुवचनम्। एकं बालकं पश्यामि चेत् भवान् क्रीडन्तं बालकं पश्यतु। इदानीं बहु बालकाः सन्ति, क्रीडन्तः सन्ति, तान् बालकान् भवान् पश्यतु। कथं वदामि? भवान् क्रीडतः बालकान् पश्यतु, क्रीडतः बालकान् पश्यतु। स्पष्टमस्ति वा? आम्। इदानीं तादृशं वाक्यं किञ्चित् वक्तुं प्रयत्नं कुर्मः। अत्र क्रीड् धातुस्थाने अन्य धातुं योजयामः। चिन्तयतु, अत्र बालकः पठन् अस्ति इति चिन्तयतु, पठन् अस्ति। बालकाः पठन्तः सन्ति, चिन्तयतु। क्रीडन्तः सन्ति, पठन्तः सन्ति। इदानीं तदेव वाक्यं वदतु पुनः। क्रीडन्तः स्थाने पठन्तः, बालकाः पठन्तः सन्ति। इदानीं द्वितीया विभक्तौ वदन्तु, भवान् पठतः। क्रीडतः बालकान् पश्यति। इदानीं पठ् धातु आनयतु अत्र। क्रीड स्थाने पठ्, बालकाः पठन्तः सन्ति, भवान् पठतः बालकान् पश्यतु। स्पष्टं वा? आम्। इदानीं चिन्तयतु, छात्राः लिखन्तः सन्ति, छात्राः लिखन्तः सन्ति। इदानीं द्वितीया विभक्तौ प्रयोगं करोतु, छात्राः लिखन्तः सन्ति। शिक्षकः लिखतः छात्रान् आह्वयति।
उत्तमम् उत्तमम्। शिक्षकः लिखतः छात्रान् आह्वयति। उत्तमम्। इतोपि कोऽपि वक्तुम् इच्छति वा? हा, अस्तु, रूपाणि पश्यामः एकवारं। कथमस्ति? बहुवचनरूपाणि। क्रीड धातु, क्रीडन्ति वर्तमानकाले प्रेजेंट इंडेफिनिट मध्ये वा सिंपल प्रेजेंट। इदानीं क्षत्रि कंटिन्यूअस् टेन्स मध्ये कथं वदामः? क्रीडन्तः बालकाः क्रीडन्तः सन्ति। क्रीडन्तः बालकाः, तस्य द्वितीया विभक्ति कथं भवति? क्रीडतः बालकान्। कर्मकारके वा कर्मणि द्वितीया कर्मकारके आङ्ग्लभाषया किमपि ऑब्जेक्टिव केस इति वदन्ति। ऑब्जेक्टिव केस मध्ये क्रीडतः बालकान् आह्वयतु वा क्रीडतः बालकान् पश्यन्तु। क्रीडन्तः द्वितीया, प्रथमा क्रीडन्तः, प्रथमा बहुवचनं क्रीडन्तः, द्वितीया बहुवचनं क्रीडतः। तथैव स्था धातु तिष्ठन्ति, प्रथमा बहुवचनं तिष्ठन्तः, द्वितीया बहुवचनं तिष्ठतः। दृश्यते वा? आं महोदय। वदन्तः वदतः। सत्यम्। अग्रे? रक्षन्तः रक्षतः। आम्। निन्दन्तः निन्दतः। हम्म। अनुसरन्तः अनुसरतः। लिखन्तः लिखतः। पृच्छन्तः पृच्छतः। गायन्तः गायतः। स्मरन्तः स्मरतः। उत्तमम्। इदानीं वाक्यप्रयोगं कुर्मः वा? अहम् एकं सरलं वाक्यं स्थापयतु। अहं क्रीडतः बालकान् आह्वयामि वा क्रीडतः बालकान् पश्यामि। तिष्ठतः, एकः बालकः तत्र तिष्ठति। बहुवचने प्रयोगं करोतु, द्वितीया विभक्ति। बहु चिन्तनीयं नास्ति, एकमेव वाक्यं चिन्तयतु। भवान् क्रीडतः बालकान् पश्यतु, तत्रैव योजयतु न। भवान् तिष्ठतः बालकान् आह्वयतु, एवं योजयतु। सरलवाक्यं वदन्तु आरम्भे, अनन्तरं पुस्तके अन्यवाक्यानि सन्ति, वयं तदा पठामः। माता अर्थस्य तिष्ठतः अवगमः। शिशुन् आह्वयति। उत्तमम् उत्तमम्। अग्रे? वदतः। पिता वदतः शिशुन् आह्वयति। हाँ, सरलं। चिन्तयतु, छात्राः श्लोकं वदन्ति। छात्राः श्लोकं वदन्तः सन्ति। श्लोकं वदन्तः सन्ति। तो शिक्षकः श्लोकं वदतः छात्रान् किं करोति? चिन्तयतु। शिक्षकः श्लोकं वदतः छात्रान् किं करोति? शिक्षकः श्लोकं वदतः छात्रान् उत्साहं ददाति। उत्तमं, बहु उत्तमम्। ददाति वदति चेत् पुनः चतुर्थी विभक्ति आगच्छति। छात्रेभ्यः आगच्छति। तर्हि वाक्ये किं भविष्यति महोदय? अभिनन्दनं करोति वा किमपि। ददाति विहाय किमपि वक्तुं शक्नोति। ददाति प्रयोगं करोति चेत् पुनः चतुर्थी विभक्ति आगच्छति, दानार्थे चतुर्थी भवति न। जनाः रक्षतः आरक्षकान् अभिनन्दनं कुर्वन्ति। उत्तमम् उत्तमम्। नमस्कुर्वन्ति अपि वक्तुं शक्यते। नमः योगे चतुर्थी, किन्तु यदा नमस्करोति इति वदामः तदा चतुर्थी न भवति पुनः। नमस्कारं करोति, नमस्करोति तदा न भवति। केवलं नमः योगे चतुर्थी भवति। देशं रक्षतः
सैनिकान् वयं किं कुर्मः? देशं रक्षतः सैनिकान् वयं प्रणमामः, न किम्? अस्तु, अग्रे इतोपि पदानि अत्र सन्ति। एतानि पदानि स्वीकृत्य चेष्टां कुर्वन्तु। माता निन्दतः शिशून् उपदेशं ददातु न भविष्यति। जनाः निन्दति निन्दतः जनान् भर्त्सयन्ति, भर्त्सयन्ति, हाँ, तिरस्कारं कुर्वन्ति, भर्त्सयन्ति। निन्दतः जनान् सर्वे भर्त्सयन्ति, न वा? अग्रे अनुसरति, सन्मार्गे अनुसरतः छात्रान् जनाः हाँ, अभिवादनं कुर्वन्ति। वाह, बहु उत्तमं, बहु उत्तमम्। प्रायः स्पष्टमस्ति विषयं। हाँ, किञ्चित् अग्रे पुस्तके एव पश्यन्तु। पुस्तके इतोपि वाक्यानि सन्ति। 14 वाक्यं, 13 वाक्यं। भवान् क्रीडतः बालकान् पश्यतु, तूष्णीं तिष्ठतः कर्मकरान् स्वामी आक्षिप्तवान्। तूष्णीम् इत्युक्ते चुप् थाका, तिष्ठतः कर्मकरान्। आक्षिप्तवान् इत्युक्ते आक्षेपं कृतवान्। किमर्थं किमपि न वदति, आक्षेपं करोति सः स्वामी। तूष्णीं तिष्ठतः छात्रान् शिक्षकः आक्षिप्तवान् वक्तुं शक्नोति। सम्यक् उत्तरं वदतः बालकान् आचार्यः श्लाघितवान्, प्रशंसां कृतवान् इति, श्लाघितवान्। पूर्वं किमपि उत्साहं दत्तवान् इति उक्तवती आसीत् न भगिनी? तो श्लाघितवान् वक्तुं शक्नोति। श्लोकं वदतः छात्रान् शिक्षकः श्लाघितवान्। स्पष्टं वा? वेदं रक्षतः पण्डितान् को वा मानयति, सर्वे नमस्कुर्वन्ति। वेदं रक्षतः पण्डितान्। निन्दतः दुर्जनान्, दुर्जनाः किं कुर्वन्ति? निन्दन्ति सर्वदा। दुर्जनाः निन्दन्तः भवन्ति सर्वदा। निन्दतः दुर्जनान् सर्वे भर्त्सयन्ति वा दूरीकुर्वन्ति। न्यायम् अनुसरन्त अधिकारिणः सर्वे आद्रियन्ते, समादरं कुर्वन्ति, आदरं कुर्वन्ति सर्वे। लिखतः छात्रान् मा आह्वय, तेषां लेखनं नष्टं भविष्यति न, डिस्टर्ब् भविष्यति, तदर्थं लिखतः छात्रान् मा आह्वय। मार्गं पृच्छन्तः पान्थं प्रति मार्गं दर्शितम्। अस्तु, अग्रे एतत् सर्वमासीत् पुंलिङ्गे प्रयोगः। अग्रे नपुंसकलिङ्गे क्षत्रियप्रत्ययस्य नपुंसकलिङ्गे अपि प्रयोगः कथं भवति इति किञ्चित् पश्यामः। एकनिमेषः। प्रथमं तु प्रथमाविभक्तौ कथं भवति इति। नपुंसकलिङ्गे तद् पुंलिङ्गे भवति गच्छन्, पश्यन् इति, अन् इति रूपम् अन्ते आगच्छति न, किन्तु नपुंसकलिङ्गे भवति गच्छत् इति। गच्छति क्षत्रिप्रत्यय पुंलिङ्गे कथं भवति? गच्छन्। नपुंसकलिङ्गे कथं भवति? गच्छत्।
स्पष्टं वा? नपुंसकलिङ्गे गच्छत्। इदानीं चलति, चलति इति शत्रुप्रत्ययः पुंलिङ्गे कथं भवति? चलति, चलन्, प्रथमविभक्तौ एव वदामि, चलति चलन्। नपुंसकलिङ्गे चलत्, अत्र अन् स्थाने अथ् इति आगच्छति, नकारस्थाने तकारः आगच्छति, त त इति आगच्छति। स्पष्टं वा? नपुंसकलिङ्गे अत्र वाक्यानि, पुस्तकस्य वाक्यानि एव तत्र दर्शयामि, पश्यन्तु। दृश्यते वा? आम्। आं महोदय। अस्ति उद्याने पुष्पं विकसत् अस्ति। किमर्थं विकसत् इति? पुष्पं, पुष्पम् इति नपुंसकलिङ्गं। पूर्वं बालकः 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 इति आसीत्, बालकः, छात्रः, शिक्षकः, पुंलिङ्गशब्दः। इदानीम् अत्र पुष्पम् अस्ति, पुष्पं नपुंसकलिङ्गशब्दः, तो पुष्पं विकसन् अस्ति न भविष्यति, विकसत् अस्ति। नपुंसकलिङ्गे शत्री प्रयोगः भवति कथं? विकसत्। वि उपसर्ग कस् धातु, कस् धातु, शत्रुप्रत्ययः, नपुंसकलिङ्ग प्रथमा एकवचनं, नपुंसकलिङ्गे विकसत् अस्ति। उद्याने पुष्पं विकसत् अस्ति। चलति, चलति इति पुंलिङ्गे किं भवति? चलन्, पुंलिङ्गे चलन्, बालकः चलन् अस्ति। इदानीं कार्यं चिन्तयतु, कार्यं, कार्यम् इति नपुंसकलिङ्ग, तो कार्यं चलत् अस्ति, कार्यं चलन् अस्ति न भवति, पुंलिङ्गे चलन् अस्ति, नपुंसकलिङ्गे चलत् अस्ति, कार्यं चलत् अस्ति। संस्कृतप्रचारकार्यं सम्यक् प्रचलत् अस्ति, चलत् अस्ति इति। वृक्षात् पर्णं पतत् अस्ति, इत्युक्ते पतति इति अर्थः, पतत् अस्ति। पर्णानां पतनं चलति, शत्रुप्रयोगः। बालकः वा शिशुः पुंलिङ्ग, पतन् अस्ति, इदानीं पर्णं नपुंसकलिङ्ग, तदर्थं पतत् अस्ति। यन्त्रागारे यन्त्रं शब्दं कुर्वत् अस्ति, पुंलिङ्गे किं भवति? कुर्वन् अस्ति, पुंलिङ्गे कुर्वन् अस्ति। इदानीं शब्दं नपुंसकलिङ्गशब्दः, शब्दं कुर्वत् अस्ति। जलबन्धात् जलं निर्गच्छत् अस्ति, जलं, जलम् इति नपुंसकलिङ्ग, तदर्थं निर्गच्छत् अस्ति। गच्छन् पुंलिङ्गे अस्ति, गच्छन्, नपुंसकलिङ्गे गच्छत्। स्पष्टमस्ति वा एतद् विषयं? नपुंसकलिङ्गे कथं भवति इति? आं महोदय। नपुंसकलिङ्गे एकवचने एतादृशं भवति, बहुवचने पतत्, बहुवचने पतन्ति, एवं ह्रस्व इकारः, विकसन्ति। अस्तु, प्रथमवाक्यमेव पश्यन्तु, प्रथमवाक्यं, उद्याने पुष्पं विकसत् अस्ति, उद्याने पुष्पं विकसत् अस्ति। तो इदानीं यदि वदामि पुष्पाणि, तर्हि पुष्पाणि विकसन्ति सन्ति, विकसत् अस्ति, अस्ति इति एकवचने, विकसत् इत्यस्य बहुवचनं विकसन्ति, पुनः अस्ति इत्यस्य बहुवचनं सन्ति। पुष्पाणि विकसन्ति सन्ति। स्पष्टं वा? संस्कृतप्रचारकार्याणि सम्यक् प्रचलन्ति सन्ति, प्रचलन्ति सन्ति। स्पष्टं वा? वृक्षात् पर्णानि पतन्ति सन्ति, पतत् अस्ति बहुवचने,
पतन्ति सन्ति। एवं भवति। इदानीं चिन्तयतु नक्षत्राणि, द्वादशवाक्यं पश्यतु। आकाशे नक्षत्रं स्फुरत् अस्ति एकवचने, आकाशे नक्षत्रं स्फुरत् अस्ति, बहुवचने स्फुरन्ति सन्ति। आकाशे नक्षत्राणि स्फुरन्ति सन्ति। महोदय मार्गे स्क्रीन् यानं, हा वदतु वदतु। दृश्यते महोदय, स्क्रीन् पूर्वे न दृश्यते तदर्थं महोदय। पुस्तकं सर्वेषां पार्श्वे अस्ति न वा? अत्र नेट्वर्क् समस्या अस्ति सर्वदा। इदानीं सम्यक् अस्ति स्क्रीन्। हा, हा। स्वयं पुस्तके एव पश्यन्तु, चिन्ता नास्ति। द्वादशवाक्यं किमस्ति? आकाशे नक्षत्राणि स्फुरन्ति सन्ति। अर्थः स्पष्टः न वा? नक्षत्राणि बहुवचनं न, नपुंसकलिङ्ग बहुवचनं। नक्षत्रं नक्षत्राणि, स्फुरत् स्फुरन्ति, एवं अस्ति सन्ति। नपुंसकलिङ्गे कथं रूपं भवति? चलत् चलन्ति, एकवचनं बहुवचनं। चलत् चलन्ति, विकसत् विकसन्ति, गच्छत् गच्छन्ति, एवं एकवचने बहुवचने। स्फुरत् स्फुरन्ति, आकाशे नक्षत्राणि स्फुरन्ति सन्ति। गच्छत् गच्छन्ति, यानं गच्छत् अस्ति, यानं चलत् वा विमानं चलत् अस्ति, विमानं गच्छत् अस्ति, यानं गच्छत् अस्ति, बहुवचने यानानि गच्छन्ति सन्ति, यानानि गच्छन्ति सन्ति, विमानानि गच्छन्ति सन्ति, एवं। वृक्षात् पर्णानि पतन्ति सन्ति, पतन्ति पर्णानि वायुना नीतानि। पर्णानि पतन्ति सन्ति, तानि पत्राणि, तानि पर्णानि वायुद्वारा दूरे नीतानि। वायु तद् दूरं नीतवान् वायुः। तो वृक्षात् पतन्ति पर्णानि वायुना दूरे नीतानि। लोके प्रचलन्ति युद्धानि शान्तिप्रियाणां हृदये खेदं जनयति। शान्तिप्रियाणां हृदये खेदं दुःखं जनयति। संसारे प्रचलन्ति युद्धानि। अस्तु, द्वितीया विभक्ति अपि समानं रूपमस्ति। नपुंसकलिङ्गे बहु सरलं। प्रथमा विभक्ति यथा, द्वितीया विभक्ति तथैव, तत्र भेदः नास्ति, समानं। मानवः नश्यत् वस्त्रं यथा त्यजति तथा आत्मा नश्यत् शरीरं त्यजति। गीतायाम् अस्ति न, वासांसि जीर्णानि यथा विहाय इति। शरीरं किमस्ति? नश्यत् अस्ति। नश्यत् शरीरम्, आत्मा किं करोति? त्यजति। यथा नश्यत् वस्त्रं, यद् वस्त्रं पुरातनं जायमानम् अस्ति, पुरातनं जायमानं नश्यमानं, नश्यत् नश्यत् वस्त्रं। नश्यत् वस्त्रं, मानवः यथा नश्यत् वस्त्रं त्यक्त्वा नूतनवस्त्रं धरति, तथैव आत्मा नश्यत् शरीरं त्यजति। बहुवचने अपि समानं। प्रथमा विभक्ति मध्ये यथा आसीत् तथैव द्वितीया विभक्ति मध्ये। वृक्षात् पतन्ति आम्रफलानि बालाः सङ्गृह्णन्ति। फलानि पतन्ति सन्ति वृक्षतः, वृक्षतः फलानि पतन्ति सन्ति। तो पतन्ति फलानि बालाः गृह्णन्ति, बालाः स्वीकुर्वन्ति वा गृहे नयन्ति। बस। सम्यक् कार्यम् अकुर्वत् यन्त्रं तन्त्रज्ञं समीकरोति। तन्त्रज्ञः समीकरोति। तन्त्रज्ञः सम्यक् कार्यं अकुर्वत् यन्त्रं समीकरोति। समीकरोति माने सम्यक् करोति इति, ठीक ठाक करोति। यत् यन्त्रं सम्यक् कार्यं न करोति, सम्यक् कार्यं न कुर्वत् अस्ति,
तद् अकुर्वत् इति अर्थः माने सम्यक् कार्यं न कुर्वत् अस्ति इति, न कुर्वत् इति अकुर्वत्। तो यत् यन्त्रं सम्यक् कार्यं न कुर्वत् अस्ति, तत् यन्त्रं सम्यक् कार्यम् अकुर्वत् यन्त्रं समीकरोति। कः समीकरोति? तन्त्रज्ञः, इंजीनियर वा यः यन्त्रं सम्यक् करोति सः। युद्धकाले आकाशे गच्छत् शत्रुविमानं सैनिकाः पातयन्ति। विमानं गच्छत् अस्ति आकाशे, इदानीं गच्छत् विमानं सैनिकाः पातयन्ति। तत्र गच्छन्तम् इति न भवति, कारणं नपुंसकलिङ्गे प्रथमा द्वितीया समानं, गच्छत् गच्छत्, गच्छन्ति गच्छन्ति समानं भवति। अस्तु, अग्रे केचन अभ्यासप्रश्नाः दत्ताः सन्ति, वयं तद् कर्तुं शक्नुमः आनन्देन। एकवचने अस्ति, एकवचने लेखनीयं क्रीडन् छात्रः। द्वितीया विभक्ति लेखनीया, यथा क्रीडन् छात्रः क्रीडन्तं छात्रं, रुदन् शिशुः रुदन्तं शिशुं। भवन्तः वदन्तु अग्रे कुत्रचित् समस्या अस्ति चेत् अहं वदिष्यामि। अग्रे पचन् सुरेन्द्रः, द्वितीया विभक्ति कथं भविष्यति? पचन्तं सुरेन्द्रं। उत्तमम् उत्तमम्। खादन् जनकः, वदन्तु खादन्तं जनकं। जनकं, खादन्तं जनकं। धावन् अग्रजः, धावन्तम् अग्रजम्। उत्तमं। पिबन् पितृव्यः, पिबन्तं पितृव्यम्। किमस्ति? स्खलन् नरेन्द्रः, फलन्तं नरेन्द्रम्। आरोहन् शिक्षकः, आरोहन्तं शिक्षकम्। चोरयन् गोपालः, चोरयन्तं गोपालम्। उत्तमं। वयं वाक्यप्रयोगं कर्तुं शक्नुमः। नवनीतं चोरयन्तं गोपालं, माता दृष्टवती वा, यशोदा दृष्टवती वा, गोपी भर्त्सितवती, गोपी गृहीतवती। उत्तिष्ठन् प्रभाकरः वा उत्तिष्ठन् सूर्यः, किं भविष्यति? उत्तिष्ठन्तं प्रभाकरम्, उत्तिष्ठन्तं सूर्यम्। एकं वाक्यं निर्माणं करोति वा? उत्तिष्ठन्तं प्रभाकरं वयं किं कुर्मः? तं प्रभाकरं नमस्करोमि। उत्तमम्। उत्तिष्ठन्तं प्रभाकरं नमामि वा नमस्करोमि। उत्तमं। चिन्तयन् आचार्यः, द्वितीया विभक्ति। चिन्तयन्तम् आचार्यम्। आचार्यम्। उत्तमम्। अग्रे एतेषां बहुवचनरूपाणि लेखनीयानि। गायन्तं गायकं, बहुवचने गायतः गायकान्। एवं। गायकः सत्यं सत्यं। गायकम् इति द्वितीया विभक्ति एकवचने गायकं छात्रं, बहुवचने किं भवति? गायकान् छात्रान्। तो क्षत्रियरूपमपि गायन्तं गायतः, क्रीडन्तं क्रीडतः इति पूर्वं दर्शितवान् अहं। क्रीडतः क्रीडन्तं छात्रं, क्रीडतः छात्रान्, गायन्तं गायकं गायतः गायकान्। अग्रे वदतु। स्मरन्तं नाविकं, स्मरतः नाविकान्। उत्तमं। पृच्छन्तं शिक्षकं, पृच्छतः शिक्षकान्। उत्तमं। पृच्छतः शिक्षकान् अहम् उत्तरं वदामि। सूचयन्तं नायकं, सूचयतः नायकान्। शालयन्तं रजतं, शालयन्तः रजकान्। शालयतः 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 रजतान्। पश्यन्तं वीक्षकं, पश्यतः वीक्षकान्। पश्यतः वीक्षकान्। अनुसरन्तं पुत्रं,
अनुसरतः पुत्रान् पुत्रान् सम्यक् सम्यक् पठन्तं चालकं पठतः चालकान् चालकान् उत्तमम् इदानीं वाक्ये प्रयोगः करणीयः गणेशः पठन् पुत्रः आहूतवान् अशुद्धमस्ति न वा अत्र किमस्ति गणेशः कर्ता अस्ति कर्तरि प्रथमा पठन् पुत्र इति कर्मपदमस्ति आहूतवान् इति क्रियापदमस्ति पदत्रयमत्र दत्तमस्ति कोष्ठके प्रथमकोष्ठके गणेशः इति कर्ता द्वितीयकोष्ठके कर्मपदं तृतीयकोष्ठके तत्र क्रियापदमस्ति तो कर्मणि कर्मपदे का विभक्तिः द्वितीया विभक्तिः अस्माभिः योजनीया तो गणेशः पुत्रम् आहूतवान् पुत्रः आहूतवान् न भवति पुत्रम् आहूतवान् द्वितीया विभक्तिः योजनीया तो पुत्रः कीदृशः पठन् पुत्रः तस्य द्वितीया किं भविष्यति पठन्तं पुत्रं गणेशः पठन्तं पुत्रम् आहूतवान् स्पष्टमस्ति वा सर्वेषां कृते आम् महोदय अग्रे अग्रिमवाक्यं कः पठति गणेशः लिखन्तं छात्रं स्मृतवान् उत्तमं अग्रे गणेशः रुदन्तं शिशून् उन्नीतवान् शिशून् न किम् आं न न शिशून् शिशु न न न न अत्र तु तद् नास्ति एकवचने शिशून् शिशुं रुदन्तं रुदन्तं शिशुम् उन्नीतवान् उन्नीतवान् अन्य कूले उत्थापितवान् इति क्रोडे अग्रे गणेशः स्खलन्तं वृद्धं गृहीतवान् गृहीतवान् स्खलन् इत्युक्ते पतन् वृद्धः पतति न वृद्धः अटनसमये चलनसमये वृद्धः पतति स्खलति इति तो पतनसमये वा स्खलनसमये वृद्धं गृहीतवान् कीदृशं वृद्धं स्खलन्तं वृद्धम् अग्रे अग्रे गणेशः गायन्तं स्नेहितं श्लाघितवान् उत्तमम् गणेशः हसन्तं जनकं दृष्टवान् गणेशः चिन्तयन्तम् अनुजं पृष्टवान् उत्तमम् उत्तमं बहु उत्तमम् अग्रे किमस्ति रेखाङ्कितानां शब्दानां बहुवचनरूपाणि उपयुज्य वाक्यानि पुनः लेखनीयानि बहुवचनं जपन्तं भक्तम् इदानीं बहुवचने प्रयोगः करणीयः भवान् जपतः भक्तान् मा पीडयतु एकवचने भक्तं मा पीडयतु एकं भक्तम् इदानीं भक्तान् मा पीडयतु भक्ताः सन्ति जपन्तः भक्ताः सन्ति तो इदानीं जपतः भक्तान् मा पीडयतु स्पष्टं वा आम् महोदय अग्रिमवाक्यं बहुवचने परिवर्तयन्तु महेशः धावतः बालकान् स्पृष्टवान् उत्तमम् अग्रे माता क्षीरं पीबतः बालान् दृष्टवती उत्तमम् सन्मार्गे सन्मार्गे गच्छतः सज्जनान् जनाः श्लाघन्ते ये जनाः सन्मार्गे गच्छन्तः भवन्ति सन्मार्गे गच्छतः जनान् सन्मार्गे गच्छतः सज्जनान् जनाः श्लाघन्ते प्रशंसां कुर्वन्ति इति अग्रे गायतः गायकाः नर्तकः आहूतवान् उत्तमम् भक्त्या नमतः साधकान् देवी उत्थापितवती कोऽपि भूमौ पतित्वा यदि नमस्कारं करोति पादस्पर्शं करोति तदा वयम् उत्थापयामः न उपरि तदेव दूरदर्शनम् अग्रे दूरदर्शनं पश्यतः पुत्रान् जनकः तर्जितवती जनकः तर्जितवती न भविष्यति
अत्र अशुद्धमस्ति जनकः जनकः तर्जितवान्। हा हा जननी जनकः अस्ति चेत् जननी जननी तर्जितवती। सत्यं दूरदर्शनं पश्यतः पुत्रान् जननी तर्जितवती। सत्यं सत्यं बहु उत्तमम्। अग्रे पदसङ्ग्रहः इति अस्ति। तो तत्र किञ्चित् पूर्वपठिताः व्याकरणांशाः अत्र सन्ति अस्माकं शिक्षापाठ्यक्रमात् पूर्वं परिचय, पुनः प्रवेशपरिचय इति पुस्तकमासीत्। तत्रापि तादृशपदसङ्ग्रहः आसीत्। अत्र जनि धातु वा जन् धातु इति अस्ति। तस्य लट् लकारे वर्तमानकाले कथं रूपं भवति? जायते, जायते। कर्मवाच्ये कर्मणि प्रयोगे भवति जन्यते। कर्तरि प्रयोगे एक्टिव वॉइस कर्तृवाच्य वा कर्तरि प्रयोगे किं भवति? जायते। कर्मणि प्रयोगे जन्यते। पुनः भविष्यत्काले लिट् लकारे जनिष्यते इति रूपम्। पुनः तव्यत् प्रत्ययः यत् करणीयं कर्तव्यम् इति तत्र किं भवति? जनितव्यम्। अन्यर् प्रत्यययोगे किं भवति? जननीयम्। पुनः क्त प्रत्ययः इति एकमस्ति। कर्मणि प्रयोगे व्यवहारः भवति। इत्युक्ते कर्मवाच्ये तस्य व्यवहारः भवति। तद् पुंलिङ्गे भवति जातः, स्त्रीलिङ्गे जाता, नपुंसकलिङ्गे भवति जातम् इति। जातः, जाता, जातम् अत्र लिखितं नास्ति। नपुंसकलिङ्गे अपि भवति जातम्। दुर्घटना जाता। हम्म, एवं मरणं जातं भविष्यति। अनन्तरं जातवान्, जातवती। जातवान् इत्युक्ते जन्मग्रहणं कृतवान् चिन्तयतु। जातवान्। अहं अनिपुरग्रामे जातवान्। सञ्चयिता भगिनी कुत्र जातवती? शिल्चरे वा? आं महोदय। भवती शिल्चरे जातवती। अस्तु। जायमानः तत् शानच् प्रत्ययः। इदानीं वयं किं पठन्तः स्मः? क्षत्रिप्रयोगः, क्षत्रिप्रत्ययः। तो यदि एतद् धातुप्रकारद्वयं भवति न, परस्मैपदी धातवः, पुनः आत्मनेपदिनः धातवः। परस्मैपदी धातुना सह क्षत्रिप्रत्ययस्य व्यवहारः भवति कण्टिन्यूस् टेन्स् मध्ये। पुनः यदि आत्मनेपदी धातु अस्ति, जायते इति आत्मनेपदी धातु, जनि धातु आत्मनेपदी, जनि धातु। यत्र ते ते इति आगच्छति, जायते, सेवते, लज्जते, कम्पते। लट् लकारे यत्र वर्तमानकाले ते इति श्रूयते, तद् आत्मनेपदी धातवः। आत्मनेपदी धातुभिः सह तद् शानच् प्रत्ययः भवति शत्रुस्थाने। परस्मैपदी धातु अस्ति चेत् क्षत्रिप्रत्ययः, आत्मनेपदी धातु अस्ति चेत् क्षत्रिस्थाने शानच् प्रत्ययः। अर्थः समानः, कण्टिन्यूस् इति। जायमानः इत्युक्ते चलत्। यत् अनन्तरं किमस्ति? ना इति लिखितं। किमर्थं? स्त्रीलिङ्गे भवति चेत् जायमाना इति भवति। जायमानः, जायमाना। नपुंसकलिङ्गे अपि भवति जायमानम् इति, जायमानम्। अग्रे चिन्तयतु, सूर्योदयः जायमानः अस्ति। तादृशं किमपि स्त्रीलिङ्गशब्दः अस्ति चेत् जायमाना अस्ति। संस्कृतप्रचारः जायमानः अस्ति। स्त्रीलिङ्गे किमपि शब्दं तादृशम् आगच्छति चेत् जायमाना अस्ति। चर्चा, इदानीं चर्चा चलति न, चर्चा जायमाना अस्ति, चर्चा जायमाना अस्ति। किमपि नपुंसकलिङ्गः अस्ति चेत् जायमानम् अस्ति। एवं जनित्वा,
त्वा प्रयोगे अहम भारतवर्षे जनित्वा गर्वम् अनुभवामि। जनित्वा जन्मग्रहणं कृत्वा इति अर्थः। ल्यप् प्रयोगं भवति चेत् प्रजन्य। त्वा त्वा प्रत्ययस्य यदा प्रयोगं भवति तस्मिन् अर्थे एव ल्यप् प्रत्ययः अस्ति यदा उपसर्ग आगच्छति। जन धातु अस्ति, अग्रे उपसर्ग आगच्छति, प्र उपसर्ग, तदा त्वा स्थाने किं भवति, ल्यप् भवति, प्रजन्य। अर्थः समानः। अहं भारते प्रजन्य गर्वम् अनुभवामि, आनन्दम् अनुभवामि इति। जनितुम् अहं पुनः भारतवर्षे जनितुम् इच्छामि, तुमुन् प्रत्ययः। एकस्य धातोः भिन्न भिन्न रूपाणि, भिन्न भिन्न रूपेण तत्र पदे पदप्रयोगः अस्ति। प्रथमं किमस्ति, प्रथमरूपं लट् लकारे कर्तरि प्रयोगे। स्पष्टमस्ति वा? जायते इति आम् महोदय। लट् लकारे कर्तरि प्रयोगे न, जन्यते कदा, लट् लकारे कर्मणि प्रयोगे। कर्मणि प्रयोगे जायते, यथा ईश्वरस्य जन्म भवति न भारतवर्षे, भारतवर्षे ईश्वरस्य जन्म जायते, ईश्वरः जायते। भारतवर्षे यदा यदा धर्मस्य ग्लानिः भवति तदा तदा ईश्वरः जायते, अत्र जन्मग्रहणं करोति सः। तो तस्य कर्मणि प्रयोगे यदा वदामः ईश्वरः जायते, ईश्वरेण जन्यते, कर्मणि प्रयोगे ईश्वरेण जन्यते। स्पष्टं? जनिष्यते इति कदा, लिट् लकारे भविष्यत्काले। जनितव्यं तव्यत् प्रत्ययः, कृत् प्रत्ययः अस्ति। जननीयम् अनीयर् प्रत्ययः, यथा कर्तव्यं, करणीयं, तदैव। जातः जाता जातम् इति क्त क्त प्रयोगः अतीतकाले कर्मणि प्रयोगे भवति। भूत अतीतकाले वा भूतकाले कर्मणि प्रयोगे भवति। जातः ईश्वरेण तत्र जातः, स्त्रीलिङ्गे जाता, नपुंसकलिङ्गे जातं, क्त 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 प्रयोगः। जातवान् जातवती इति तु अस्ति भूतकाले, क्तवतु प्रयोगः, क्तवतु प्रत्ययः, क्तवतु प्रत्ययस्य रूपं। जायमानः जायमाना इति शानच् प्रत्ययः, जनित्वा क्त्वाच् प्रत्ययः वा क्त्वा प्रत्ययः। प्रजन्य ल्यप्, जनितुं तुमुन् तुमुन् प्रत्ययः। स्पष्टं? इदानीम् अग्रे जाग्री धातु, जाग्री धातु लट् लकारे किमस्ति भवन्तः वदन्तु। जाग्री धातु लट् ति किं भवति कर्तरि प्रयोगे? जागर्ति लिखितमस्ति न वा? कर्मणि प्रयोगे किं भवति? जागर्यते, कर्मणि प्रयोगे जागर्यते, जागरण जागाय जागर्ति। सः रात्रौ आरात्रौ जागर्ति। मानसी भगिनी आरात्रौ जागर्ति वा? न महोदय। पठनार्थं भवती रात्रौ कदा पर्यन्तं जागर्ति? अहं 10वादनपर्यन्तं जागर्यामि न किम्। सम्पूर्णरूपं द्रष्टव्यं। जागरिष्यामि न किम्। तदहमपि मयापि द्रष्टव्यः, रूपः द्रष्टव्यः। जागर्मि प्रायशः। अस्तु, तस्य कर्मणि प्रयोगे किं भवति? जागर्यते, लट् लकारे एव। लिट् लकारे वा भविष्यत् काले जागरिष्यति। पुनः तव्यत् प्रयोगे, तव्यत् प्रयोग प्रत्ययं यदा युक्तं कुर्मः जागरितव्यम्। अनियर् प्रत्यये जागरणीयम्।
पुनः क्त क्त प्रयोगे जागरितः जागरिता जागरितं। सत्यं लिङ्ग अनुसारं भवति। पुनः क्तवतु प्रयोगे जागरितवान् जागरितवती। उत्तमम् उत्तमम्। अग्रे क्षत्री प्रयोगे इदानीं क्षत्री चलति जाग्रत् इति। अस्तु क्षत्री प्रयोगे जाग्रत् जाग्रति इत्युक्ते जाग्रत् इति नपुंसकलिङ्गे अस्ति, जाग्रन् इति पुंलिङ्गे भवति, स्त्रीलिङ्गे जाग्रति इति भवति। अस्तु पुनः क्त्वाच् प्रयोगे त्वा प्रयोगे जागरित्वा ल्यप् प्रयोगे भवति उपसर्ग आगच्छति प्र उपसर्ग प्रजागर्य। तुमुन् प्रयोगे किं भवति जागरितुम्। एतादृशः एव अग्रे किञ्चित् स्वयमेव पश्यन्तु। पुनः विषयः तु अवशिष्ट केचन विषयाः सरलाः सन्ति तद् स्वयमेव पश्यन्तु। पुनः यद् अवशिष्टमस्ति अग्रे कदाचित् समयं लभ्यते चेत् चर्चां करिष्यामः अग्रे। आ, आ, यदवशिष्टमस्ति अत्र काव्यकथा इत्यादि प्रायशः स्वयं पठितुं शक्नुवन्ति। यत् शक्यते स्वयं किञ्चित् पश्यन्तु अग्रे। यत्र संशयः अस्ति वा किञ्चित् कठिनमस्ति अग्रे कदाचित् पुनः मिलित्वा चर्चां करिष्यामः। अस्तु वा? समयः प्रायः समाप्तः अस्ति अद्य। चिन्तयामि अत्रैव विरमामि अद्य। अग्रे पश्यामः। धन्यवादः महोदय। उमाकान्तमहोदय श्रूयते वा? महोदय आम्। सर्वे तु सुखिनः सर्वे सन्तु निरामयाः सर्वे पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। धन्यवादः। शुभरात्रिः। पुनर्मिलामः। Very good.